ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. నిహోతా ఆహోతృషదానే విదానస్త్వేషోదీ దివాంగ్ ఆసదత్సుదక్షాః ఆదబ్ధో వ్రతప్రమతిర్వసిష్ఠः సహస్రం భర్షతి జిహ్వో అగ్నిః త్వం దూతస్తమోనః పరస్వాస్త్వం వస్య ఆవ్రేషభప్రణేత అగ్నే తోకస్యానస్తనే తనో నామ ప్రాగచ్చందీత్యద్బోధిగోపాః విధేమా తే పరమే జన్మన్నగ్నే విధేమస్తోమైరవారే సదస్థే యస్మాద్యోనే రుదారీథాగచేతం వ్రత్వే హవీం శ్రీజుహరే సమిద్ధే అగ్నే గజస్వ హవిషాగజీయాన్ సృష్టిదేష్టమభిగృణీః రాధాః త్వం హ్యసీరగిపతిరగీనాం త్వం శుక్రస్య వచాసో మనోతా భయం తేన క్షీగతే వసవ్యం దివే దివే జాగామానసదస్మ కృతిక్షుమంతం జరితారామగ్నే కృతిపతిం సపత్యస్య రాగః సైనానీకేన సవిదత్రో అస్మే గష్టా దేవాంగాగాజిష్ఠస్వస్తి అదబ్ధో గోపా ఉతనః పరస్వ అగ్నేద్యుమదుతరే వద్దీదీః జోహోత్రో అగ్నిః ప్రాథమః పితే వేళస్పదే మనూషాగత్సమిద్ధः శిగం వసానో అమృతో విచేతామరుమృజేన్యశ్రవస్యా అస్సవాజీ శూయా అగ్నిశ్చిత్రభాడుర్హవం మే విశ్వాభిర్గేర్భిరమృతో విచేతాః శ్యావారథం వహతో రోహితావోతారుషాः చక్రే విభ్రత్రः उत्तानागामजनयन्सुषोतं भवादग्निः पूर्वपेशा सुगर्भाः श्रीनागाञ्च दुक्तनामहोभिरपारे वृतो वसति पचेताः जघर्म्यग्निमविषा घृतेन प्रतिक्षियन्तं भवानानि विश्वा प्रसन्तीरश्चावगासा बृहन्तं व्यचष्ठमन्नैरभसन्दृशानम् आविश्वतः प्रत्यञ्चं जिघर्म्य रक्षसामनासा तज्जूषेत मरेयश्रेयस्प्रहयद्भर्णो अग्निर्नाभिमृशे तन्वा आजर्भूरानः ज्ञेया भागं साहसा नो वरेणत्तादूतासो मनुमद्वादेम अनोनमग्निं जुह्वा वचस्यामाधुप्रचं धनसाजो हवेमे शुधि हवामिन्द्रमारीशन्यस्यामा ते दावने वसूनां माहित्वामोर्जो वर्धिगं दिवसोगवस्सिन्धावो नक्षरन्तः सृजो महीनं दृगापिन् वः परिष्ठिता अहीनाशूरपूर्वेः अमर्त्यं जद्दासं मन्यामानमवाभिडदुःखैर्वावृधानः उक्थेष्विन्नशोर्येषु चाकं सोमेष्विन्द्ररुद्रियेषु च तुभ्ये देतागासो मन्दसानः प्रवागवे सस्रतेन शुभ्राः शुभ्रन्नुते शुष्मं वर्धिगं तशुभ्रं वज्रं बाह्वोर्दधानाः शुभ्रस्त्वमिन्द्रवावृधानो अस्मे दासेरिविषस्सूर्येण सह्याः गुहाहितं गुह्यं घोलमप्सपीवृतं मागिनं क्ष्यन्तं उतो अपोद्यां तस्तब्भां समहन्नहिं शूरवीर्येण स्तवानुता इन्द्रपूर्व्या महान्यतुस्तावा मनूताना कृतानि स्तवा वज्रं बाह्वोरुषन्तं स्तवा हरे सूर्यस्य केतो हरेणुता इन्द्रवाजयं ताघृतश्च्युतं स्वारमस्वार्ष्टां विसामना भूमेर्प्रतिष्ठारं सुतपर्वातश्चित्सरिष्यन् निपर्वातः साद्य प्रागच्छन् सम्मातर्भिर्वावशानो अक्रान् दूरे पारे वाणीं वर्धिगं तगिन्द्रेशतां धमनिं पप्रथन्नि इन्द्रो महां सिन्धुमाशिगाडं मागाविनं वृत्रमस्फुरन्निः हरे जेतां रोदासीभिगाने कनिकृततो वृष्णो अस्य वज्रात् अरोरवे दृष्णो अस्य वज्रो मानुषयन्मानुषो निजोर्वात् निमागिनो दानवस्या माया अपादगत्पिबवान् सुतस्य पिबा पिबेदं दृशोरसामं मन्दं दत्त्वा मन्दिनः सुतासाः प्रणन्दस्ते कुक्षीवर्धिगं त्वित्था सुतः पूरगिन्द्रामाव त्वे इन्द्राप्याभूमविप्राधिगं वने मरतगासपन्तः अवश्यवो धीमहि प्रशस्तिं सद्यस्ते रागो दावने स्याम श्यामतेता इन्द्रियेता ऊती आवस्यव ऊर्जं वर्धिगं तः शुष्मिन्तामय्यं चाकनामदेवास्मेर्यं रासि वीरवन्तं राशिक्षिगं रासि मित्रमस्मे राशिशर्धा इन्द्रमारुतन्नः सुजोषा सोगे च मन्दसानाः प्रवागवः पान्त्यग्राणीतिं व्यान्त्विन्नयेषो मन्दसानस्त्रिपत्सोमं पाहिद्रह्यदिन्द्र अस्मान् सुपृत्स्वाता रुद्रावृद्धिगोद्यां बृहद्भिरर्कैः बृहन्तयन्नुयेते तुरुत्रोक्थेभिर्वासुन्नमाविवाशान् स्नानासो बर्हिः पस्त्यावत्तोतायदिन्द्रवाजामग्मन् उग्रेष्विन्नशोर्मन्दसानस्त्रिगदृगेषु पाहि सोमामिन्द्र
प्रदोधो वच्मश्रोषु प्रीणानो याहरिभ्यां सुतस्यापीतं धिश्वाशवशोरगेनावृत्रमवाभिनद्दानो मूर्णवाभम् अपावृणो ज्योतिरार्यायणसो विदस्सादिदस्योरिन्द्र सने मगेता ऊतिभिस्तरं तो विश्वास्पृधार्येण तस्योन अस्मभ्यन्तत्वाष्ट्रं विश्वरोपमरं धिगस्साख्यस्य त्रिताय अस्य सोवानस्य मन्दिनस्त्रतस्यन्यर्बोधं वावृधानो अस्तः अवर्तयत्सोर्योणचक्रं भिणद्वलमिन्द्रो अङ्गीरस्वान् नूनं सा ते प्रतिवरञ्जरित्रे दूहि यदिन्द्रदक्षिणामघोणी शिक्षास्तोतृभ्यो मातीदिग्भगो नो बृहद्वादेम विदथे सुवीराः यो जात एव प्राथमो मनस्वान् देवो देवान् कृतो न पर्यभोषत यस्य शुष्माद्रोदासी अभ्यासेतान् द्रह्मस्यामह्नः सदा नासिकेन्द्राः यः पृथिवीं व्यथामानामद्रं हद्यः पर्वतां प्रकोपिताङ्गनं नात् यो अन्तरिक्षं वममे वरी यो योद्यामस्तभ्नात् सदा नासिकेन्द्राः यो हत्वा हिमरीनात् सप्तसिन्धोन्योगा उदाजादपदावलस्य यो अश्मानोरन्तरग्निं जदाना संवृक्समत्सु सदा नासिकेन्द्राः ये नेमा विश्वाच्यवाना कृता निगोदा संवर्णमधारङ्गुहाकाः श्वग्नि विगोजी गीवाङ्लक्षमादादर्यः पुष्टानि सदा नासिकेन्द्राः यं स्मा पृच्छन्ति गुहसेति घोरमुते मा हुर्णेशो अस्तीत्येनं सो अरिगः पुष्टेर्विदा इवामीना तिष्ठदस्मै धत्त सदा नासिकेन्द्राः योरध्रस्या चोदिताय हृषस्य गो ब्रह्मणो नाधामानस्य कीरेः युक्तग्रावनोगो वितासो क्षिप्रस्सतसोमस्य सदा नासिकेन्द्राः यस्याश्वासफ्रतुषि यस्य गावो यस्य ग्रामा यस्य विश्वे रथासः यस्सौर्यञ्य उषसञ्जुतानिगो अपान्नेता सदा नासिकेन्द्राः यङ्क्रन्दासी संयति विह्वये ते पेरेवार उभयगा अमित्राः समानञ्चिद्रथा मातस्थिवां सानानाः वेते सदा नासिकेन्द्राः यस्मान्नरते विजयन्ते जनाः सोऽयं युध्यावाना अवासे हवन्ते यो विश्वस्य प्रतिमानं बभूव्यो अच्युतच्युतदा नासिकेन्द्राः यशश्वातो मह्येनो दधा नाणमन्यमानान् छर्वा जघान यश्रद्धा तेनानुददात् शुद्ध्यायो तस्योर्हन्ता सदा नासिकेन्द्राः यशम्बारं पर्वते शिक्ष्यन्तं चत्वारिंशां शरद्यन्विविन्दत ओदागमानयो हिञ्जघानदानं शिगाडं सदा नासिकेन्द्राः यः सप्तरश्मरवृषभस्तु विश्मानवासृजत्सर्तावे सप्तसिन्धोन् योरोहिणमस्फोरद्वज्राबाहृद्यामारोहन्तं सदा नासिकेन्द्राः द्यावाचिदस्मै पृथिवीनामेते शुष्माच्युतस्य पर्वताभयन्ते यस्सोमपानि चतो वज्राबाहुर्यो वज्राहस्तः सदा नासिकेन्द्राः यस्सन्वन्तिमवाति यः पचं तय्यशं तय्यशाशमानमूति यस्य ब्रह्मवर्धानि यस्य सोमो यस्येदं राजः सदा नासिकेन्द्राः यस्सन्वते पचाते दुध्राजन्दर्दशिलकिल यस्सन्वते पचाते दुध्राचिद्वाजन्दर्दर्शिनकिलास सत्यः सकिलास सत्यः वयन्तान्द्रविश्वः प्रियासु सुवीरासो विदथमावादेम ऋतुर्जनिति तस्या अपस्परि मक्षु जाता आविशद्या सवर्धाते तदा हना भवत्पिप्पिषीपि गोंशोः पीयोषं प्रथमन्त दुःख्यं सध्रीमागन्ति परिबिभ्रातेः पिगो विश्वप्स्न्यागप्रभारन्त भोजानं समानोध्वा प्रवता मनुष्यदेगस्ताकृणोः प्रथमं सा स्युक्थ्याः अन्वेको वदति यद्ददाति तद्रूपा विनन्तदापा एका ईयते विश्वा एकस्य विणदस्तु दक्षतेगस्ताकृणोः प्रथमं सा स्युक्थ्याः प्रजाभ्यः पुष्टिं विभजं तास्तैरगमेव पृष्ठं प्रभवन्तमागते असन्दन्तं श्रेः पतरति भोजानि यस्ताकृणोः प्रथमं सा स्युक्थ्याः अथा कृणोः पृथिवीं सन्दृशे दिवे योधूतीनामाह्यन्नारीणक्पथः तं त्वास्तोमे भृदभर्णवाजनं देवं देवाजनं सा स्युक्थ्याः यो भोजानं तदिगासे च वर्धानमार्द्रादाशुष्कं मधुमद्दुदोहीथ सशे वधिन्निदाधिशे निदाधिशे विवस्वाति विश्वस्यैका ईशिषे सा स्युक्थ्याः यः पुष्पिणेश्च प्रस्वश्च धर्मणाधिधाने व्या अवनीरधारिगः यश्चासा मा अजानो दिव उरुरूर्वाङ्गभितः सा स्युक्थ्याः यो नार्मरं सह वा सुम्यहं तवे पृक्षाया च दासवेशाय चावाहः ऊर्जगं व्यापारविष्टमास्यामुते वाद्यपूर्वकृत्सा स्युक्थ्याः श्रुतं वायसदशा साकमाध्ये एकस्य सृष्टो यद्धा चोदमावीथ अरज्योदस्योन्समोणुद्दभीतागे सुप्राव्यो अभवस्सा स्युक्थ्याः विश्वेदनो
रोधना अस्य पौंस्यं ददुरस्मे दधरे कर्तनवेधनं षळस्तभ्नाविष्टरपञ्च सन्दृशपरि परो भवस्सा स्युक्षाः सुप्रवाचनं तवा वीरवीर्या अय्यदेकेन कृतो न विन्दसेवसो जातोष्ठीरस्य प्रभयः सहस्वतो गाचकर्थसेन्द्रविश्वा अस्युक्त्याः अरामयः सरापसस्तरा आयकं तुरुवीताये च वय्याय च श्रुतं नीचासन्तमुदानगः परावृतं प्रान्धं शोणं शवयं सा स्युक्षाः अस्मभ्यं तद्दासो दानागराधः समर्थकस्य बहुते एव सुव्यम् इन्द्रगच्चित्रं श्रावस्य अणद्योन्बृहद्वादेम वदथे सुवीराः अद्धरिगवो भरतेन्द्रागसा ममामत्रेभिः सिञ्चतामद्य धरिगवो भरतेन्द्रागसाममामत्रेभिस्सिञ्चतामद्यमन्धाः कामेः वीरसदामस्य पेतञ्जहोतवृष्टे तद्देशवष्टे अद्धरिगवो यो अपोवव्रिवांसं वृत्रं जघानाशन्येव वृक्षं तस्मागेतं भारततद्वशायं गेशगिन्द्रो हरति पीतिमस्य अद्धरिगवो यो द्रुभीकं जगानयोगा उदाजदपहि वलम्बः तस्मागेतमन्तरिक्षेण वातमिन्द्रं सोमेरोर्नोतजोर्नवस्त्रैः अद्धरिगवो यो उराणं जघाननवाचख्वां नवतिं च बाहून् यो अर्बोधमवानी च बाबाधेतमिन्द्रं सोमस्य बृथेहीनोऽथ अद्धरिगवोयस्वष्णं जघानयश्नश्नामशुषं यो व्यंसं यः पप्रणमोति यो रोधिक्रान्तस्मागिन्द्रायान्धासो जुहोत अद्धरिगवोयशतं शम्बारस्य पुरो बिभेदाश्मानेव पूर्वीः यो वर्चिनशतमिन्द्रसहस्रामपावाभरातासो मामस्मे अद्धरिगवोयशतमा सहस्रं भूम्यापस्थे पावज्जघन्वान् कुत्सस्यागोराजथिग्वस्य वीरान्याव्रेणं भरातासो मामस्मे अद्धरिगवःकर्तानाशिष्टिमस्मे वने अद्धरिगवोयन्नारः कामिगाध्ये षष्टिवहन्तो नशतातिदिन्द्रे गभस्तिपोतं भरतश्रुतागेन्द्रागसमनीयज्जवो जुहोत अद्धरिगवःकर्तानाशिष्टिमस्मे वने निपोतं वन उन्नागध्वं जुषानो हस्त्यामभिवावशे वगेन्द्रागसमं मदिरं जुहोत अद्धरिगवः पगसोदरिगथागो सोमेभिरें प्रणता भोजमिन्द्रं वेदाहमस्य न भृतं मगेतद्दित्सन्तं भोगो ततश्चीकेत अद्धरिगवोगो दिव्यसवस्वोगः पार्थिवस्य क्षम्यस्य राजा तमोर्दारन्न प्रेणतागवेनेन्द्रं सोमेऽभिस्ततपोवोऽस्तु अस्मभ्यं तद्दासो दानागराधसमर्थकस्य बहुते एव सुव्यम् इन्द्रगच्चित्रं श्रावस्य अणुद्योन् बृहद्वादेम विदुथे सुवीराः प्रघान्वस्य महतो महानि सत्यासत्यस्य करानानि वोचं त्रिगदृगेष्वापि वत्सुतस्यासमदे अहमिन्द्रो जघान अवंशेद्यामस्तभागद्बृहन्तमारोदासी अप्रणदन्तरिक्षं सुधारगत्पृथिवीं वप्रतच्च सोमस्सदामदगन्द्रश्चकार सद्मे वप्राचो विमेमागमानेर्वज्रेण खान्यातृणन्नदीनां वृथा सृजत्पथभिर्दीर्घयाते सोमस्सदामदगन्द्रश्चकार सप्रावोल्हृन् पारिगत्यादभीतेर्विश्वामधागागोधमिध्ये अग्नौ सङ्गोभिरश्वैरसृजद्रथेभिः सोमस्सदामदगन्द्रश्चकार सगीं महीं धुनिमेतोरम्नात्सो अस्नातॄणा पारिगत् स्वस्ति त उत्स्नागारगमभिप्रतस्तः सोमस्सदामदगन्द्रश्चकार सोदञ्चं सिन्धूमरिणान् महित्वा वज्रेणाना उषसः सम्पीपेश अजवसो जवनीभिर्ववृश्चन् सोमस्सदामदगन्द्रश्चकार स विद्वाङ्गापगोहङ्कनीनामावर्भवन्नुता तिष्ठत्परावृक प्रतिश्रोणस्थाद्या अनगातिष्ठ सोमस्सदामदगन्द्रश्चकार भिणद्वलमङ्गीरोभिर्विराणो विपर्वातस्य दृंहितान्यैर्त ऋणग्रोधांसि कृत्रिमान्येषां सोमस्सदामदगन्द्रश्चकार स्वप्नेनाभ्युप्याचुमोरन्धुनं च जगन्थतस्युं प्रदभीतिमावह रम्भी च दत्रा विविदेहिरं यं सोमस्सदामदगन्द्रश्चकार नूनं सा ते प्रतिवरं चरित्रे दूहीयदिन्द्रदक्षिणामघोणी शिक्षास्तोतृभ्यो मातीदिग्भगो नो बृहद्वादेम विदथे सुवीराः प्रवस्तां ज्येष्ठादमागसुष्टुतिमग्नावेव समिधाने हविर्भारे इन्द्रामुजर्यं जरयन्तमुक्षितं सनाद्यवा नमवासे हवामहे यस्मादिन्द्रात् बृहतः किञ्चने मृते विश्वान्यस्मिन् संवृताधिवीर्या जठरे सोमं तन्वी सहो महो हस्ते वज्रं भराति शीर्षनिकृतम्
नक्षोणीभ्यां परिभ्येत इन्द्रियं न सामुद्रेः पर्वतैरन्तते रथाः न ते वज्रमन्वश्नोति कश्चन गदाशवपदासि गोजाना पुरो विश्वे ह्यस्मै जितागाधिष्णवे कृतं भरन्ति वृषभागसश्चाते वृषागजस्व हविषा वदिष्टार्पबेन्द्रसामं वृषभेन भानुना वृष्णः कोषपवते मध्वा ऊर्मरवृषभान्नागवृषभागपातावे वृषाणाध्वरिगो वृषभासो अद्रागो वृषानं सोमं वृषभागासुष्वते वृषाते वज्रा उत ते वृषारथो वृषाना हरि वृषभान्यागोधा वृष्णो मदस्य वृषभत्वमेष इन्द्रसोमस्य वृषभस्य तृप्निः प्रतेना वन्नसमाने वचस्य वं ब्रह्मानागामसवाने शदाधृषिः कविन्नो अस्य वचासो निबोधिषदेन्द्रमुत्सन्नवसो निस्सदामः पुरासं बादादभ्यावा वत्सनो धेनुर्नवत्संयवास्य विप्पुषे सकर्तुते सुमतभिषतकृतो संपत्ने भर्णवृषाणोणसीमः नूनं सा ते प्रतिवरञ्जरित्रे दूहि यदिन्द्रदक्षिणामघोणे शिक्षास्तोतृभ्यो माति दिग्भगो नो बृहद्वादेम विदथे सुवीराः तदस्मै नव्यामङ्गिरस्वदर्चत शुष्मागदस्य प्रत्वथोदीराते विश्वागद्गोत्रासः सा परिवृतामदे सोमसदृंहितान्यैरागत सभोतिगोः प्रथमागधागास ओजो मिमानो मह्यमानमातीरत शूरो यो युत्सतन्वं परिव्यताशीर्षनिद्या माहिना प्रत्यामुञ्चत अधा कृणोः प्रथमं वीर्यं महद्यदस्याग्रे ब्रह्मानाशुष्मैरागः रथेष्टेन हर्यश्वेन विच्युता प्रजीर्गस्य सृते सध्र्याक् पृथा अधागो विश्वाभवानाभिमज्मने शानकृत्प्रवागा अभ्यवर्तत आद्रोदासी ज्योतिषावह्निराता नोत्सीव्यन्तमां सुदधीता समव्यगत सप्राचीनान् पर्वतान् ब्रह्मतोजासाधराचीनामकृणोदपामपाः अधारगत् पृथिवीं विश्वधाग समस्तभ्नान् मायगाद्यामावस्रसाः सा स्मारं बाहुभ्यायं पिताग्रे नोद्विश्वस्मादाजनुषा वेदासस्परे एना पृथिव्यान्निक्रविं शयध्ये वज्रेण हत्यवृणक्तु विश्वनेः अमाजूरेव पित्रो स च आसति सा मानादासदासस्त्वामी ये भगं कृथिप्राकेतुमुपामास्या भारदद्धिभागं तन्वो येन मामहाः भोजं त्वामिन्द्रवयं होवेम ददिष्ट्वमिन्द्रापां शिवाजान् अविड्ढीन्द्रचित्रिगानूते कृतिवृषण्यन्द्रवस्यासो नः नूनं सा ते प्रतिवरञ्जरित्रे दूहि यदिन्द्रदक्षिणामघोणी शिक्षास्तोतृभ्यो मातीदिग्भगो नो बृहद्वादेम विदथे सुवीराः प्रातारथो नवो योजिषश्चतुर्युगस्त्रिशकः सप्तरश्मिः त्रिकशः सप्तरश्मिः दशार्त्रो मनुष्यस्वर्षाः स इष्टिभिर्मतिभिरं ह्योभूत् सा स्मारं प्रथमं सद्वितीयामुतो तृतीयं मनोषः सहोता अन्यस्या गर्भामन्यो जनन्तसो अन्येभिस्तजेजेन्यो वृषा हरेणुकं रथ इन्द्रस्य गोजमायै सोक्तेन वचा सानवेन मोषत्वामत्र बहवो हेवे प्राणरेरमन्यजामानासो अन्ये आद्वाभ्यां हरिभ्यामिन्द्रिया ह्या चतुर्भिरा षड्भिर्होगमानः अष्टाभिर्दशभिः सोमवेगामयं सुतः सोमकमामृतस्कः आविंशत्या त्रिंशतागा ह्यरवाङ्गाशत्वारिंशता हरेभिरुजानः आपञ्चाशता सुरथेभिरिन्द्राशिष्टा सप्तप्त्या सोमपेगम् आशीत्यानावत्यागा ह्यरवाङ्गाशतेन हरिभिरुह्यमानः अयं हिते शृणोत्रेषु सोममिन्द्रत्वागा परीक्षिक्तो मदागा मम ब्रह्म अयं हिते शृणोत्रेषु सोममिन्द्रत्वा अयं हिते शृणोत्रेषु सोम इन्द्रत्वागा परीक्षिक्तो मदाय मम ब्रह्मेन्द्रिया ह्यच्छा विश्वा हरे धुरिधिश्वारथस्य पुरुत्रा हि विहव्यो बभूथास्मिन् रसवाने मादयस्व नमगिन्द्रेण सख्यं विगोषदस्मभ्यामसदक्षिणा दुहित पज्येष्ठेवरोतेकभस्तो प्रागे जिगीवां सस्याम नूनं सा ते प्रतिवरञ्जरित्रे दूहि यदिन्द्रदक्षिणामघोणी शिक्षास्तोतृभ्यो मातीदिग्भगो नो बृहद्वादेम विदथे सुवीराः अपायस्यान्धा सोमदागमनेश णस्वानस्य प्रयासः यस्मिन्निन्द्रः पृथिवी वावृधान ओको ददे ब्रह्मण्यन्तश्च नराः अस्य मन्दानो मध्वो वज्राहस्तो हेमिन्द्रो अर्णो व्रतं विवर्षत प्रयद्दिगौनसुसारान्यच्छा प्रयांसित नदीनां चक्रामन्त समाहेन इन्द्रो अर्णो अपां परैरायदहिहाच्छा समुद्रम् अजानयत् सूर्यं विदग्गाक्तुनाह्नां वगुना
वयुनानि साधत सो अप्रतिनिमनावे पुरूणीन्द्रो दाशदाशुषे हन्ति वृत्रं सद्यो यो नृभ्यो तसा यो भूत्पस्प्रदानेभ्यः सूर्यससातौ सुसन्वतयन्द्रः सूर्यमादेवो रेणङ्मर्त्यायस्तवान् आगद्रयं गुहदावद्यमस्मे भरदं षण्णेता शोदशस्यन् सरन्धगत्सदिवस्साराथिके शुष्णामुषशङ्कुया वङ्कुत्साय दिवो दासागणवतिं च नवेन्द्रः पुरो व्यैरच्छम्बारस्य एवाता इन्द्रो चथामहे मश्यवस्यात्मना वाजयन्तः अश्याम तत्साप्तामाशुषाना नमोऽवधरदेवस्य पीयोः एवाते कृत्समदाशोरमन्मा वस्य वो न वयुनानि चक्षुः ब्रह्मण्यन्ता इन्द्रतेन वीय इषमूर्जं सुक्षितं सन्नमस्युः नूनं साते प्रतिवरञ्जरित्रे दूहे यदिन्द्रदक्षिणामघोनि शिक्षास्तोतृभ्यो मातीदिग्भगो नो बृहद्वादेम विदथे सुवीराः वयन्ते वगा इन्द्रविद्युषुनः प्रभारामहे वाजिगरुणर्थं विपन्यवोदीद्यातो मनीषा सुम्नमियक्षन्तस्त्वावातो नृन् त्वन्ना इन्द्रत्वाभिरूति त्वागतो आभिष्टिपासुजनान् त्वमिनो दाशुषो वरुतेच्छाधीरभियो नक्षातित्वा स नो गवेन्द्रो जोहोत्रस्सखा शिवो न रामस्तु पाता यशंसन्तं यशमानमूर्ति पचन्तं च स्तुवन्तं च प्रणेशात् तमस्तु ष इन्द्रं तं गृणीषे यस्मिन् पुरा वा वृधुश्राशुजश्च सवस्वः कामं पीबर्दियानो ब्रह्मण्यतो नूतानस्यायोः सोऽङ्गीरसामुचथा दुष्वान् ब्रह्मा तूतोदिन्द्रो गातुमिष्णन् मुष्णन्नषससूर्येण स्तवान्नश्नसचित्यष्णथत्पूर्व्यानि सहश्रुत इन्द्रो नामादेव ऊर्ध्वो भूवन्मनुषेदस्मतामः अवप्रियमरिषसानस्य साह्वाञ्छिरो भरद्दासस्य स्वधावान् सवृत्रहेन्द्रः कृष्णगोनेः पुरन्दरो दासीरैरयद्वि अजानयन्मना वेक्षामपश्चासत्राशं संयुजामानस्य तूतोत् तस्मै तवस्या अमनोदागसत्रेन्द्रागदेवेभिरर्णासातो प्रतिगदस्य वज्रं बाह्वोर्धुरहत्तीदस्योन्पुर आगासीर्नितारेत् नूनं साते प्रतिवरञ्जरित्रे दूहि यदिन्द्रदक्षिणामघोनि शिक्षास्तोतृभ्यो मातीदिग्भगो नो बृहद्वादेम विदथे सुवीराः विश्वजिते धनजिते स्वर्जिते सत्राजिते नृचिता उर्वराजिते अश्वजिते गोजिते अब्जिते भरेन्द्रागसोमयी जताय हरिगतम् अभिभुवे बिभङ्गाय वन्वते शाल्हागसः मानागवेधसे तु विग्रिये वह्नाय दुष्टरीतवे सत्रासा हेणमगिन्द्रागवोचत सत्रासाहो जानभक्षो जानं स्यश्च वा नो युध्मो अनुजोषा मुक्षितः वृतञ्चगस्सहोरर्विक्ष्वारित इन्द्रस्य वोचं प्रकृतानि वीर्या अनानदो वृषभो दोधातो वधोगं भीरर्श्वो असामष्टकाव्यः रध्रतो दश्नता नो वेलितस्पृथुरन्द्रेषु यज्ञ उषसस्वरजनत यज्ञेन गातुमप्तुरो विद्रिरेधियो हिन्वाना उषजो अवस्यवाः अभिस्वर मनीषिणाः अभिस्वरा निषदागा आवस्सवगिन्द्रे हिन्वाना द्रवीणान्याशत इन्द्रश्रेष्ठान् द्रवीणानधेहि चित्तिं दक्षसभगत्वमस्मे पोषं मृगीणामरिष्टं तनूनां स्वाद्मानं वाचसूदिनित्वमह्नां त्रिगद्रुगेश महेशो गवाशरं तु विशुष्मत्त्रिपत्सोमामभिपद्विष्णूना सुतं यथा वाशत सगें ममादमहे कर्मकर्ता वे महामुरं सैनं सश्च देवो देवं सत्यमिन्द्रं सत्यगिन्दोः अधत्विषीमाङ्गभ्योजा साकृवै युधा भावदारो दासीय प्रणदस्य मज्मना प्रवावृधे अधत्तान्यञ्जठरे प्रेमार्चितसैनं सश्च देवो देवं सत्यमिन्द्रं सत्यगिन्दोः साकं जातः हतो न साकमोजा सावक्षित साकं वृद्धो वीर्यैः सा सहरमृधो विचर्षणिः दाताराधस्तवते काम्यं वसुसैनं सश्च देवो देवं सत्यमिन्द्रं सत्यगिन्दोः तवत्यन्नर्यं धृतोपा इन्द्रप्रथमं पूर्व्यं दिव्यप्रवाच्यं कृतं यद्देव सशवासा प्रारीणा असं मृणन्नपः भुवद्विश्वाभ्यादेव मोजा सा विदादूर्जं शतक्रातुर्विदादिशम् गणानां त्वा गणपातिं हवामहे कविं कावीनामोपश्रावस्तमं ज्येष्ठराजं ब्रह्माणां ब्रह्मणस्पत आनश्वन्वन्नोतिभिः सीतसादानं देवाश्चित्ते असुर्यप्रचेतसो बृहस्पते यज्ञियं भागमानुषुः उस्रा एव सूर्यो ज्योतिषामहो विश्वेशामिज्जानिता ब्रह्माणामसि आविबाध्या परिरापस्तमां सदज्योतिष्मन्तं रथामृतस्यातिष्ठसि बृहस्पते भीममामित्रतं भानं रक्षोहणं
गोत्रभिदं सर्विदं सुनीतभिर्नगसित्रागासेजनयस्तुभ्यन्दाशानतमं होष्णवत् ब्रह्मद्विषस्तपानो मन्यमीरासि बृहस्पते महितत्ते महित्तनं नतमं होणदोरतं कुतश्च नारागतस्तुर्नर्दागाविनाः विश्वागतस्माध्वरसो निबाधसेयं सुगोपारक्षासि ब्रह्मणस्पते सन्नो गोपाः पाथिकद्विचक्षणस्तव वृतागामतभिर्जरामः बृहस्पते गो नो अभिह्वरो ददे स्वातं मर्तुदुच्छना हरस्वती तवा गो नो मर्चिगादनागसोरातीवा मर्तः सा नुको वृकाः बृहस्पते अपतं वर्तगा पथः सुगन्नो अस्यै देववीतये कृधि त्रातारं तातनूनां हवामहे वस्पर्तरधिवक्तारामस्मयं बृहस्पते देवनिदो निबर्हगमादुरे वा उत्तारं सुम्नमुन्नाशन् स्विगा आवगं सुवृधा ब्रह्मणस्पते स्पारहावसो मनुष्यादादीमहि यानो दूरे तलितो गा अरात् गोभिसन्ति जम्भगाता नप्ससाः ता नप्ससाः ता नप्ससा ता नप्नसाः बृहस्पते ता नप्सा ता नप् त्वगावगमुत्तमं धीमहि त्वगावगमुत्तमं धीमहि वग बृहस्पते प्रीणासस्नीनायुजा वगमुत्त ब्रह्मणस्पते स्पार्हावसो मनुष्यादाधीमहि यानो दूरे तलितो गा आरात् गोभिसन्ति जम्भगाता नप्नसाः त्वगावगमुत्तमं धीमहि वग बृहस्पते प्रीणास वगमुत्तमं धीमहि त्वगावगमुत्तमं धीमहि वगो बृहस्पते प्रीणासस्नीनायुजा मानो दुःशंसो अभिदुप्सरीषतप्रशंसा मति त्वगावगमुत् मानो दुःशंसो अभिदुप्स मानो दुःशंसो अभिदुप्सरीषतप्रशंसा मतिभिस्तारिषीमहि अनानदो वृषभो जग्मीराहवं निष्टप्ता शत्रुं प्रतानासुसासिः असीसुत्तरनिगा ब्रह्मणस्पतो उग्रस्याजिद्दमिदा वेल्लुहर्षिणाः अदेवेन नमासा गौरीशन्नितीशा अदेवेन मनसा गौरीशन्नितीशासामुग्रो मन्यामानो जिघांसते बृहस्पते मा प्रणक्तस्या नो वधो निकर बृहस्पते मा प्रणक्तस्या नो वधो निकर्म मन्युं दरेव सशर्धातः भरेषु हव्यो नमासोपसद्यो गन्ता वाजेषु सनीता धनं विश्वागदर्यो आभिदिप्स्वो ओ बृहस्पतिर्विवावरहारथाङ्गिव तेजिष्ठगातपनी रक्षसस्तपगे त्वा निदेदाधिरे दृष्टवीर्यम् आविस्तत्कृष्व यदसत्तौक्थ्या बृहस्पते विपारिरापो अर्दिग बृहस्पते अतियदर्हो अर्हाद्युं बृहस्पते अतियदर्यो अर्हाद्युमत्विभातिकृतो मज्जनेषु यद्दीदयच्छवासरतप्रजात तदस्मासु द्रवीणं देहि चित्रं माणस्तेनेभ्यो ये अभिद्रुहस्पते नीरामिनो रिपवोन्येषु जागृधुः आदेवानामोहादेव वृगो हृदि बृहस्पते आदेवानामोहादेव वृगो हृदि बृहस्पते आदेवानामोहादेव वृगो हृदि बृहस्पतेन परस्सां नो विदुः विश्वेभ्यो हित्वा भवानेभ्यस्परितुष्टादानत्सां नः कविः सरेणचिद्रेणगा ब्रह्माणस्पतिर्द्रुहो हन्ता महर्तस्याधर्तरि तव श्रिये व्याजिहीत परवातो गवाङ्गोत्रमुदुसृजो गदङ्गिरः इन्द्रेण युजातमासा परिवृतं बृहस्पते निरपामोब्जो अर्णवं ब्रह्माणस्पते त्वमस्य यन्ता सूक्तस्या बोधितनायञ्च जिन्व विश्वं तद्भद्रं यदवन्ति देवा बृहद्वादेम विदथे सुवीराः ॐ सेमा मा विड्ढि प्रभृतं ईशीषे हरिः ॐ।